ध्रुवं देवा बृहस्पति ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवेण हविषा तस्मै देवाधिब्रुवन् अयं च ब्रह्मणस्पतिः ध्रुवाचो ध्रुवा पृथिवी ध्रुवं विश्वमिदं जगतो ध्रुवाः पर्वतायिने ध्रुवो राजा दिशामयं इहैवैधिनाव्यधिष्ठाः पर्वत इवापि चाचलिः इन्द्रैवेह ध्रुवस्तिष्ठा इह राष्ट्रमो डिण्डिमो डोलाडुं बुडुडुण्डु भाण्डुवलयः कुर्वन्तु वां मङ्गलं सावधान सुमुहूर्ते सावधान सुलग्ने सावधान श्री सीतारामस्वामी ध्यान सावधान। अवसरात् शुष्कनारिकेल शकलान् निवेदयामि भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ऋतं त्वा सत्येन परिषिञ्चामि इति सायं परिषिञ्चति अमृतमस्तु अमृतोपस्तमसि योग्यमाङ्गल्याधिष्ठान् देवताभ्यो नमः यथाशक्ति देवाधिब्रुवन् अयं च ब्रह्मणस्पतिः अयं मुहूर्तस्तु मुहूर्तोऽस्तु अयं मुहूर्तस्तु मुहूर्तोऽस्तु मुहूर्तकाले दिव्याग्नां नवानां यानाम् आनुकूल्यता फलसिद्धिरस्तु